अथ षड्विंशः सर्गः। स तु तत्र दशग्रीवः सह सैन्येन वीर्यवान् अस्तं प्राप्ते दिनकरे निवासं समरोचयत्। उदिते विमले चन्द्रे तुल्यपर्वतवर्चसे प्रसुप्तं सुमहत्सैन्यं नाना प्रहरणायुधम्। रावणस्तु महावीर्यो निषण्णः शैलमूर्धनि सददर्श गुणांस्तत्र चन्द्रपादपशोभितान्। कर्णिकारवनैर्दीप्तैः कदम्बबकुलैस्तथा पद्मिनीभिश्च फुल्लाभिर्मन्दाकिन्याजलैरपि चम्पकाशोकपुन्नाग मन्दारतरुभिस्तथा शूतपाटललोध्रैश्च प्रियङ्वर्जुनकेतकैः तगरैर्नारिकेलैश्च प्रियालपनसैस्तथा एतैरन्यैश्च तरुभिरुद्भासितवनान्तरे। किन्नरामदनेनार्ता रक्ता मधुरकण्ठिनः समं सम्प्रजगुर्यत्र मनस्तुष्टिविवर्धनम्। विद्याधरा मदक्षीवा मदरक्तान्तलोचनाः योषिद्भिः सह सङ्क्रान्ताश्चिक्रीडुर्जहृषुश्च वै। घण्टानामिव सन्नादः शुश्रुवे मधुरस्वनः अप्सरो गणसङ्घानां गायतां धनदालये। पुष्पवर्षाणि मुञ्चन्तो नगाः पवनताडिताः शैलं तं वासयन्तीव मधुमाधवगन्धिनः। मधुपुष्परजः प्रिक्तं गन्धमादाय पुष्कलं प्रभवौ वर्धयन् कामं रावणस्य सुखोऽनिलः। गेयात् पुष्पसमृद्ध्या च शैत्यात् वायोर्गिरेर्गुणात् प्रवृत्तायां रजन्यां च चन्द्रस्योदयनेन च। रावणः स महावीर्यः कामस्य वशमागतः विनिश्वस्य शशिनं समवैक्षत। एतस्मिन्नन्तरे तत्र दिव्याभरणभूषिता सर्वाप्सरोवरारम्भा पूर्णचन्द्रनिभानना। दिव्यचन्दनलिप्ताङ्गी मन्दारकृतमूर्धजा दिव्योत्सवकृतारम्भा दिव्यपुष्पविभूषिता। चक्षुर्मनोहरं पीनं मेखलादामभूषितं समुद्वहन्ती जघनं रतिप्राभृतमुत्तमम्। कृतैर्विशेषगैरार्द्रैः षडर्तुकुसुमोद्भवैः बभावन्यतमेव श्रीः कान्तिश्रीद्युतिकीर्तिभिः। नीलं सतोयमेघाभं वस्त्रं समवगुण्ठिता यस्या वक्त्रं शशिनिभं भ्रुवौ चापनिभे शुभे। ऊरू करिकराकारौ करौ पल्लवकोमलौ
सैन्यमध्येन गच्छन्ति रावणेनोपलक्षिता तां समुत्थाय गच्छन्तीं कामबाणवशं गतः करे गृहीत्वा लज्जन्तीं स्मयमानोऽभ्यभाषत क्व गच्छसि वरारोहे कां सिद्धिं भजसे स्वयं कस्याभ्युदयकालोऽयं यस्त्वां समुपभोक्ष्यते त्वदाननरसस्याद्य पद्मोत्पलसुगन्धिनः सुधामृतरसस्येव कोऽद्य तृप्तिं गमिष्यति स्वर्णकुम्भनिभौ पीनौ शुभौ भीरुनिरन्तरौ कस्योरः स्थलसंस्पर्शम् दास्यतस्ते कुचाभिमौ सुवर्णचक्रप्रतिमम् स्वर्णदामचितं पृथु अध्यारोक्ष्यति कस्तेऽद्य जघनं स्वर्गरूपिणम् मद्विशिष्टः पुमान् कोऽद्य शक्रो विष्णुरथाश्विनौ मामतीत्य हि यच्च त्वं यासि भीरुन शोभनम् विश्रमत्वं पृथुश्रोणि शिलातलमिदं शुभम् त्रैलोक्ये यः प्रभुश्चैव मदन्यो नैव विद्यते तदेवं प्राञ्जलिः प्रौहो याचते त्वां दशाननः भर्तुर्भर्ता विधाता च त्रैलोक्यस्य भजस्व माम् एवमुक्ता ब्रवीद्रह्मा वेपमाना कृताञ्जलिः प्रसीद नार्हसे वक्तु मीदृशं त्वं हि मे गुरुः अन्येभ्योऽपि त्वया रक्ष्या प्राप्नुयां दर्शनं यदि तद्धर्मतः स्नुषा तेऽहं तत्त्वमेतद्ब्रवीमि ते अथाब्रवीद्दशग्रीवश्चरणाधो मुखीं स्थितां रोमहर्षमनुप्राप्तां दृष्टमात्रेण तां तदा सुतस्य यदि मे भार्या ततस्त्वं हि स्नुषा भवेः बाढमित्येव सारम्भा प्राह रावणमुत्तरम् धर्मतस्ते सुतस्याहं भार्या राक्षसपुङ्गव पुत्रः प्रियतरः प्राणैर्भ्रातुर्वैश्रवणस्य ते विख्यातस्त्रिषु लोकेषु नलकूवर इत्ययम् धर्मतो यो भवेद् विप्रः क्षत्रियो वीर्यतो भवेत् क्रोधाद्यश्च भवेदग्निः क्षान्त्या च वसुधा समः तस्यास्मि कृतसङ्केता लोकपालसुतस्य वै तमुद्दिश्य तु मे सर्वं विभूषणमिदं कृतं यथा तस्य हि नान्यस्य भावो मां प्रतितिष्ठति तेन सत्येन मां राजन् मोक्तुमर्हस्य रिन्दमा स हि तिष्ठति धर्मात्मा मां प्रतीक्ष्य समुत्सुकः तत्र विघ्नं तु तस्येह कर्तुं नार्हसि मुञ्च मां सद्भिराचरितं मार्गं गच्छ राक्षसपुङ्गव माननीयो मम त्वं हि पालनीया तथास्मि ते
एवमुक्तो दशग्रीवः प्रत्युवाच विनीतवत् स्नुषास्मि यदवोचस्त्वमेकपत्नीष्वयं क्रमः देवलोकस्थितिरियं सुराणां शाश्वती मता पतिरप्सरसां नास्ति न चैकस्त्री परिग्रहः एवमुक्त्वा सतां रक्षो निवेश्य च शिलातले कामभोगाभिसंरक्तो मैथुनायोपचक्रमे सा विमुक्ता ततो रम्भा भ्रष्टमाल्यविभूषणा गजेन्द्राक्रीडमथिता नदीवाकुलतां गता लुलिताकुलकेशान्ता करवेपितपल्लवा पवनेनावधूतेव लता कुसुमशालिनी सा वेपमाना लज्जन्ति भीता करकृताञ्जलिः नलकूवरमासाद्य पादयोर्निपपातः तदवस्थां च तां दृष्ट्वा महात्मा नलकूवरः अब्रवीत् किमिदं भद्रे पादयोः पतितासि मे सा वै निःश्वसमाना तु वेपमाना कृताञ्जलिः तस्मै सर्वं यथा तत्त्वमाख्यातुमुपचक्रमे एष देवदशग्रीवः प्राप्तो गन्तुं त्रिविष्टपम् तेन सैन्यसहायेन निशेयं परिणामिता आयान्ति तेन दृष्टास्मि त्वत्सकाशमरिन्दमा गृहीता तेन पृष्टास्मि कस्य त्वमिति रक्षसा मया तु सर्वं यत् सत्यं तस्मै सर्वं निवेदितम् काममोहाभिभूतात्मा नाश्रौषीत् तद्वचो मम याच्यमानो मया देव स्नुषा तेऽहमिति प्रभो तत्सर्वं पृष्ठतः कृत्वा बलात् तेनास्मि धर्षिता एवं त्वमपराधं मे क्षन्तुमर्हसि सुब्रत न हि तुल्यं बलं सौम्य स्त्रियाश्च पुरुषस्य हि एतच्छ्रुत्वा तु संक्रुद्धस्तदा वैश्रवणात्मजः दर्शनां तां परां श्रुत्वा ध्यानं सम्प्रविवेशः तस्य तत्कर्म विज्ञाय तदा वैश्रवणात्मजः मुहूर्तात् क्रोधतां राक्षस्तोऽयं जग्राह पाणिना गृहीत्वा सलिलं सर्वमुपस्पृश्य यथाविधि उत्ससर्ज तदा शापं राक्षसेन्द्राय दारुणम् अकामातेन यस्मात् त्वं बलात् भद्रे प्रधर्षिता तस्मात् स युवती मन्यां नाकामामुपयास्यति यदा ह्यकामां कामार्तो दर्शयिष्यति योषितम् मूर्धा तु सप्तधा तस्य शकली भविता तदा तस्मिन्नुदाहृते शापे ज्वलिताग्निसमप्रभे देवदुन्धवयो नेदु पुष्पवृष्टिश्च खाच्युता पितामहमुखाश्चैव सर्वे देवाः प्रहर्षिताः ज्ञात्वा लोकगतिं सर्वां
तस्य मृत्यु च रक्षसः ऋषयः पितरश्चैव प्रीतिमापुरनुत्तमाम् श्रुत्वा तु स दशग्रीवस्तं शापं रोमहर्षणम् नारीषु मैथुनी भावं नाकामास्वभ्यरोचयत् तेन नीताः स्त्रियः प्रीतिमापुः सर्वाः पतिव्रताः नलकूवरनिर्मुक्तं शापं श्रुत्वा मनः प्रियम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे षड्विंशः सर्गः। अथ सप्तविंशः सर्गः। कैलाशं लङ्घयित्वा तु ससैन्यबलवाहनः आससाद महातेजा इन्द्रलोकं दशाननः। तस्य राक्षससैन्यस्य समन्तादुपयास्यतः देवलोके बभौ शब्दो विद्यमानार्णवोपमः। श्रुत्वा तु रावणं प्राप्तमिन्द्रश्चलित आसनात् देवानथाब्रवीत् तत्र सर्वानेव समागतान् आदित्यांश्च वसून् रुद्रान् साध्यांश्च समरुद्गणान् सज्जाभवत युद्धार्थं रावणस्य दुरात्मनः। एवमुक्तास्तु शक्रेण देवाः शक्रसमायुधि सन्नह्य सुमहासत्त्वा युद्धश्रद्धा समन्विताः। स तु दीनः परित्रस्तो महेन्द्रो रावणं प्रति विष्णोः समीपमागत्य वाक्यमेतदुवाचः। विष्णो कथं करिष्यामि रावणं राक्षसं प्रति अहोति बलवद्रक्षो युद्धार्थमभिवर्तते। वरप्रदानाद् बलवान् न खल्वन्येन हेतुना तत्तु सत्यं वचः कार्यं यदुक्तं पद्मयोनिना। तद्यथा नमुचिर्भृत्रो बलिर्नरकशंवरो त्वद्बलं समवष्टभ्य मया दग्धास्तथा कुरु। न इहन्यो देवदेवेश त्वद्रिते मधुसूदन गतिः परायणं चापि त्रैलोक्ये सचराचरे। त्वं हि नारायणः श्रीमान् पद्मनाभः सनातनः त्वयेमे स्थापिता लोकाः शक्रश्चाहं सुरेश्वर। त्वया सृष्टमिदं सर्वं त्रैलोक्यं सचराचरं त्वामेव भगवन् सर्वे प्रविशन्ति युगक्षये। तदा चक्ष्वो यथा तत्त्वं देवदेव मम स्वयं असि चक्रसहायस्त्वं योत्स्यसे रावणं प्रति। एवमुक्तः स शक्रेण देवो नारायणः प्रभुः अब्रवीन्न परित्रासः कर्तव्यः श्रूयतां च मे। न तावदेष दुष्टात्मा शक्यो जेतुं सुरासुरैः हन्तुं चापि समासाद्य वरदानेन दुर्जयः। सर्वथा तु महत्कर्म करिष्यति बलोत्कटः राक्षसः पुत्रसहितो दृष्टमेतन्निसर्गतः।
यत्तु मां त्वमभासिष्ठा युध्यस्वेति सुरेश्वर नाहं तं प्रतियोत्स्यामि रावणं राक्षसं युधि नाहत्वा समरे शत्रुं विष्णुः प्रतिनिवर्तते दुर्लभश्चैव कामोऽद्य बरगुप्ताद्धिरावणात् प्रतिजाने च देवेन्द्र त्वत्समीपे शतक्रतो भवितास्मि यथा स्याहं रक्षसो मृत्युकारणम् अहमेव निहन्तास्मि रावणं सपुरःसरम् देवतानन्दयिष्यामि ज्ञात्वा कालमुपागतम् एतत्ते कथितं तत्त्वं देवराज शचीपते युध्यस्व विगतत्रासः सुरैः सार्धं महाबल ततो रुद्राः सहादित्या वसवो मरुतोऽश्विनौ सन्नद्धा निर्ययुस्तूर्णं राक्षसानभितः पुरात् एतस्मिन्नन्तरे नादः शुश्रुवे रजनीक्षये तस्य रावणसैन्यस्य प्रयुद्धस्य समन्ततः ते प्रबुद्धा महावीर्या अन्योन्यमभिवीक्ष्य वै सङ्ग्राममेवाभिमुखा अभ्यवर्तन्त हृष्टवत् ततो दैवतसैन्यानां संक्षोभः समजायत तदक्षयं महासैन्यं दृष्ट्वा समरमूर्धनि ततो युद्धं समभवत् देवदानवरक्षसां घोरं तुमुलनिर्हादं नानाप्रहरणोद्यतम् एतस्मिन्नन्तरे शूरा राक्षसा घोरदर्शनाः युद्धार्थं समवर्तन्त सचिवा रावणस्य ते मारीचश्च प्रहस्तश्च महापार्श्वमहोदरौ अकम्पनो निकुम्भश्च शुकः सारण एव च संह्लादो धूम्रकेतुश्च महादंष्ट्रो घटोदरः जम्बुमाली महाराधो विरूपाक्षश्च राक्षसः सुप्तघ्नो यज्ञकोपश्च दुर्मुखो दूषणः खरः त्रिशिराः करवीराक्षः सूर्यशत्रुश्च राक्षसः महाकायोऽतिकायश्च देवान्तकनरान्तकौ एतैः सर्वैः परिवृतो महावीर्यौर्महाबलः रावणस्यार्यकः सैन्यं सुमाली प्रविवेशः सदैवतगणान् सर्वान् नानाप्रहरणैः शितैः व्यध्वंसयत्समं क्रुद्धो वायुर्जलधरानिव तद्दैवतबलं राम हन्यमानं निशाचरैः प्रणुन्नं सर्वतो दिग्भ्यः सिंहनुन्ना मृगा इव एतस्मिन्नन्तरे शूरो वसूनामष्टमो वसुः सावित्र इति विख्यातः प्रविवेश रणाजिरम् सैन्यैः परिवृतो हृष्टैर्नाना प्रहरणोद्यतैः त्रासयन् शत्रुसैन्यानि प्रविवेश रणाजिरम् तथादित्यौ महावीर्यौ त्वष्टा पूषा च तौ समम्
निर्भयौ सह सैन्येन तदा प्रविशतां रणे ततो युद्धं समभवत् सुराणां सह राक्षसैः क्रुद्धानां रक्षसां कीर्तिं समरेष्वनुवर्तिनाम् ततस्ते राक्षसाः सर्वे विबुधान् समरे स्थितान् नानाप्रहरणैर्घोरैर्जघ्नुः शतसहस्रशः देवाश्च राक्षसान् घोरान् महाबलपराक्रमान् समरे विमलैः शस्त्रैरुपनिन्युर्यमक्षयम् एतस्मिन्नन्तरे राम सुमाली नाम राक्षसः नानाप्रहरणैः क्रुद्धस्तत्सैन्यं सोऽभ्यवर्तत सदैवतबलं सर्वं नानाप्रहरणैः शितैः व्यध्वंसयत संक्रुद्धो वायुर्जलधरं यथा ते महाबाणवर्षैश्च शूलप्रासैः सुदारुणैः हन्यमानाः सुराः सर्वे न व्यतिष्ठन्त संहताः ततो विद्राव्यमाणेषु दैवतेषु सुमालिना वसूनामष्टमः क्रुद्धः सावित्रो वै व्यवस्थितः संवृतः स्वैरथानीकैः प्रहरन्तं निशाचरम् विक्रमेण महातेजा भारयामास संयुगे ततस्तयोर्महद्युद्धमभवल्लोमहर्षणम् सुमालिनो वसोश्चैव समरेष्वनिवर्तिनोः ततस्तस्य महाबाणैर्वसुना सुमहात्मना निहतः पन्नगरथः क्षणेन विनिपातितः हत्वा तु संयुगे तस्य रथं बाणशतैश्चितम् गदां तस्य वधार्थाय वसुर्जग्राह पाणिना ततः प्रगृह्य दीप्ताग्रां कालदण्डोपमां गदाम् तां मूर्ध्नि पातयामास सावित्रो वै सुमालिनः सा तस्योपरि चोल्काभा पतन्ती विभवौ गदा इन्द्रप्रमुक्ता गर्जन्ति गिरामिव महाशनिः तस्य नैवास्ति न शिरो न मांसं ददृशे तदा गदया भस्मतां नीतं निहतस्य रणाजिरे तं दृष्ट्वा निहतं संख्ये राक्षसास्ते समन्ततः व्यद्रवन् सहिताः सर्वे क्रोशमानाः परस्परं विद्राव्यमाणा वसुना राक्षसानावतस्थिरे इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 17 सर्गः। अथ 28 सर्गः। सुमालिनं हतं दृष्ट्वा वसुना भस्मसात्कृतं स्वसैन्यं विद्रुतं चापि लक्षयित्वार्दितं सुरैः ततः स बलवान् क्रुद्धो रावणस्य सुतस्तदा निवर्त्य राक्षसान् सर्वान् मेघनादो व्यवस्थितः सरथेनाग्निवर्णेन कामगेन महारथः अभिदुद्रावसेनां तां वनान्यग्निरिव ज्वलन् ततः प्रविशतस्तस्य विविधायुधधारिणः
विदुद्रुवुर्दिशः सर्वा दर्शनादेव देवताः न बभूव तदा कश्चित् युयुत्सोरस्य सम्मुखे सर्वानाविद्य वित्रस्तांस्ततः शक्रो ब्रवीत् सुरान् नो भेतव्यं न गन्तव्यं निवर्तध्वं रणे सुराः एष गच्छति पुत्रो मे युद्धार्थमपराजितः ततः शक्रसुतो देवो जयन्त इति विश्रुतः रथेनाद्भुतकल्पेन संग्रामे सोऽभ्यवर्तत ततस्ते त्रिदशाः सर्वे परिवार्य शचीसुतम् रावणस्य सुतं युद्धे समासाद्य प्रजघ्निरे तेषां युद्धं समभवत् सदृशं देवरक्षसाम् महेन्द्रस्य च पुत्रस्य राक्षसेन्द्रसुतस्य च ततो मातलिपुत्रस्य गोमुखस्य स रावणी सारथेः पातयामास शरान् कनकभूषणान् शचीसुतश्चापि तथा जयन्तस्तस्य सारथिम् तं चापि रावणी क्रुद्धः समन्तात् प्रत्यभिद्यत स हि क्रोधसमाविष्टो बली विस्फारिते क्षणः रावणी शक्रतनयं शरवर्षैरवाकिरत् ततो नानाप्रहरणान् क्षितधारान् सहस्रशः पातयामास संक्रुद्धः सुरसैन्येषु रावणिः शतघ्नी मुसलप्रास गदा खड्ग परश्वदान् महान्ति गिरिशृङ्गाणि पातयामास रावणिः ततः प्रव्यथिताः लोकाः संजज्ञे च तमस्ततः तस्य रावणपुत्रस्य शत्रुसैन्यानि निघ्नतः ततस्तद्दैवतबलं समन्तात्तं शचीसुतं बहुप्रकारमस्वस्थमभवच्छरपीडितम् नाभ्यजानन्त चान्योन्यं रक्षो वा देवताथवा तत्र तत्र विपर्यस्तं समन्तात् परिधावत देवा देवान्निजघ्नुस्ते राक्षसान् राक्षसास्तदा सम्मूढास्तमसाच्छन्ना व्यद्रवन्न परे तथा एतस्मिन्नन्तरे वीरः पुलोमा नाम वीर्यवान् दैत्येन्द्रस्तेन सङ्गृह्य शचीपुत्रोपवाहितः सङ्गृह्य तं तु दौहित्रं प्रविष्टः सागरं तदा आर्यकः सहितस्यासीत् पुलोमा येन सा शची ज्ञात्वा प्रणाशं तु तदा जयन्तस्याथ देवताः अप्रहृष्टास्ततः सर्वा व्यथिताः सम्प्रदुद्रुवुः रावणिस्त्वथ संक्रुद्धो बलैः परिवृतः स्वकैः अभ्यधावत देवांस्तान् मुमोच च महास्वनम् दृष्ट्वा प्रणाशं पुत्रस्य दैवतेषु च विद्रुतं मातलिं चाह देवेशो रथः समुपनीयताम् स तु दिव्यो महाभीमः
सज्जैव महारथ उपस्थितो मातलिना बाह्यमानो महाजवः ततो मेघारथे तस्मिन् स्थटिद्वन्तो महाबलाः अग्रतो वायुचपला नेदुः परमनिस्वनाः नानावाद्यानि वाद्यन्त गन्धर्वाश्च समाहिताः न नृतुश्चाप्सरः सङ्गा निर्याते त्रिदशेश्वरे रुद्रैर्वसुभिरादित्यै रश्मिभ्यां समरुद्गणैः वृतो नाना प्रहरणैर्निर्ययौ त्रिदशाधिपः निर्गच्छतस्तु शक्रस्य परुषः पवनो बभौ भास्करो निष्प्रभश्चैव महोल्काश्च प्रपेदिरे एतस्मिन्नन्तरे शूरो दशग्रीवः प्रतापवान् आरुरोहरथं दिव्यं निर्मितं विश्वकर्मणा पन्नगैः सुमहाकायैर्वेष्टितं लोमहर्षणैः येषां निःश्वासवातेन प्रदीप्तमिव संयुगे दैत्यैर्निशाचरैश्चैव सौरथः परिवारितः समराभिमुखो दिव्यो महेन्द्रं सोऽभ्यवर्तत पुत्रं तं वारयित्वा तु स्वयमेव व्यवस्थितः सोऽपि युद्धाद् विनिष्क्रम्य रावणिः समुपाविशत् ततो युद्धं प्रवृत्तं तु सुराणां राक्षसैः सह शस्त्राणि वर्षतां तेषां मेघानामिव संयुगे कुम्भकर्णस्तु दुष्टात्मा नानाप्रहरणोद्यतः नाज्ञायत तदा राजन् युद्धं केनाभ्यपद्यत दन्तैः पादैर्भुजैर्हस्तैः शक्तितोमरमुद्गरैः येन तेनैव संक्रुद्धस्ताडयामास देवताः स तु रुद्रैर्महाघोरैः संगम्याथ निशाचरः प्रयुद्धस्तैश्च संग्रामे क्षतः शस्त्रैर्निरन्तरम् बभौ शस्त्रा तनुः कुम्भकर्णाक्षरन्न श्री विद्युस्तनित निर्घोषो धारावानिवतो यदः ततस्तद्राक्षसं सैन्यं प्रयुद्धं समरुद्गणैः रणे विद्रावितं सर्वं नाना प्रहरणैस्तदा केचिद् विनिहताः कृत्ताश्चेष्टन्ति स्म महीतले वाहनेष्ववसक्ताश्च स्थिता एवापरे रणे रथान्नागान् खरानुष्ट्रान् पन्नगांस्तुरगांस्तथा शिशुमारान् वराहांश्च पिशाच बदनानपि तान् समालिङ्ग्य बाहुभ्यां विष्टब्धाः केचिदुत्थिताः देवैस्तु शस्त्रसंभिन्ना मम्रिरे च निशाचराः चित्रकर्म इवा भाति सर्वेषां रणसंप्लवः
निहतानां प्रसुप्तानां राक्षसानां महीतले शोणितोदकनिष्पन्दा काकगृध्रसमाकुला प्रवृत्ता संयुगमुखे शस्त्रग्राहवती नदी एतस्मिन्नन्तरे क्रुद्धो दशग्रीवः प्रतापवान् निरीक्ष्य तु बलं सर्वं दैवतैर्विनिपातितम् सतं प्रतिविगाह्याशु प्रवृद्धं सैन्यसागरम् त्रिदशान् समरे निघ्नन् शक्रमेवाभ्यवर्तत ततः शक्रो महच्चापं विस्फार्य सुमहास्वनं यस्य विस्फारनिर्घोषैः स्तनन्ति स्म दिशो दश तद्विकृष्य महच्चाप मिन्द्रो रावणमूर्धनि पातयामास शशरान् पावकादित्यवर्चसः तथैव च महाबाहुर्दशग्रीवो निशाचरः शक्रं कार्मुकबिभ्रष्टैः शरवर्षैरवाकिरत् प्रयुध्यतो रथतयोर्बाणवर्षैः समन्तत नाज्ञायत तदा किञ्चित् सर्वं हितमसावृतम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 28 सर्गः। अथ 29 सर्गः। ततस्तमसि सञ्जाते सर्वे ते देवराक्षसाः आयुध्यन्त बलोन्मत्ताः सूदयन्तः परस्परम् ततस्तु देवसैन्येन राक्षसानां बृहद्बलम् दशांशं स्थापितं युद्धे शेषं नीतं यमक्षयम् तस्मिंस्तु तामसे युद्धे सर्वे ते देवराक्षसाः अन्योन्यं नाभ्यजानन्त युद्धमानाः परस्परम् इन्द्रश्च रावणश्चैव रावणिश्च महाबलः तस्मिंस्तमोजालभृते मोहमीयुर्नते त्रयः स तु दृष्ट्वा बलं सर्वं रावणो निहतं क्षणात् क्रोधमभ्यगमत्तीव्रं महानादं च मुक्तवान् क्रोधात् सूतं च दुर्धर्षः स्यन्दनस्थमुवाचः परसैन्यस्य मध्येन यावदन्तो नयस्व माम् अद्यैतान् त्रिदशान् सर्वान् विक्रमैः समरे स्वयं नानाशस्त्रमहासारैर्नयामि यमसादनम् अहमिन्द्रं वधिष्यामि धनदं वरुणं यमम् त्रिदशान् विनिहत्याशु स्वयं स्थास्याम्यथोपरि विषादो नैव कर्तव्यः शीघ्रं वाहय मे रथम् द्विः खलु त्वां ब्रवीम्यद्य यावदन्तं नयस्व माम् अयं स नन्दनोद्देशो यत्र वर्तामहे वयं नयमामद्य तत्र त्वा मुदयो यत्र पर्वतः तस्य तद्वचनं श्रुत्वा तुरगान् स मनोजवान्
आदिदेशाथ शत्रूणां मध्ये नैव च सारथिः तस्य तं निश्चयं ज्ञात्वा शक्रो देवेश्वरस्तदा रथस्थः समरस्थस्तान् देवान् वाक्यमथाब्रवीत् सुराः शृणुत मद्वाक्यं यत्तावन्मम रोचते जीवन्नेव दशग्रीवः साधु रक्षो निगृह्यताम् एष यतिबलः सैन्ये रथेन पवनौजसा गमिष्यति प्रवृद्धोर्मिः समुद्र इव पर्वणि नैहेष हन्तु शक्योऽद्य वरदानात् सुनिर्भयः तद्ग्रहीष्यामहे रक्षो यत्ता भवत संयुगे यथा बलौ निरुद्धे च त्रैलोक्यं भुज्यते मया एवमेतस्य पापस्य निरोधो मम रोचते ततोऽन्यं देशमास्थाय शक्रः सन्त्यज्य रावणम् अयुध्यत महाराज राक्षसांस्त्रासयन् रणे उत्तरेण दशग्रीवः प्रविवेशानिवर्तकः दक्षिणेन तु पार्श्वेन प्रविवेश शतक्रतुः ततः स योजनशतं प्रविष्टो राक्षसाधिपः देवतानां बलं सर्वं शरवर्षैरवाकिरत् ततः शक्रो निरीक्ष्याथ प्रणष्टं तु स्वकं बलं न्यवर्तयदसम्भ्रान्तः समावृत्य दशाननम् एतस्मिन्नन्तरे नादो मुक्तो दानवराक्षसैः हा हतास्मा इति ग्रस्तं दृष्ट्वा शक्रेण रावणम् ततो रथं समास्थाय रावणिः क्रोधमूर्छितः तत्सैन्यमतिसंक्रुद्धः प्रविवेश सुदारुणम् तां प्रविश्य महामायां प्राप्तां पशुपतेः पुरा प्रविवेश सुसंरब्धः तत्सैन्यं समभिद्रवत् स सर्वा देवतास्त्यक्त्वा शक्रमेवाभ्यधावत महेन्द्रश्च महातेजा नापश्यच्च सुतं रिपोः विमुक्तकवचस्तत्र बध्यमानोऽपि रावणिः त्रिदशैः सुमहावीर्यैर्न चकार च किञ्चन सौमातलिं समायान्तं ताडयित्वा शरोत्तमैः महेन्द्रं बाणवर्षेण भूय एवाभ्यवाकिरत् ततस्त्यक्त्वा रथं शक्रो विससर्ज च सारथिम् ऐरावतं समारुह्य मृगयामास रावणिम् स तत्र मायाबलवान् अदृश्योऽथान्तरिक्षगः इन्द्रं माया परिक्षिप्तं कृत्वा स प्राद्रवच्छरैः स तं यदा परिश्रान्तमिन्द्रं जज्ञेथ रावणिः तदैनं मायया बद्ध्वा स्वसैन्यमभितो नयत् तं तु दृष्ट्वा बलात्तेन नीयमानं महारणात् महेन्द्रममराः सर्वे किं नु स्यादित्यचिन्तयन् दृश्यते न समायावी
शक्रजित् समितिञ्जयः विद्यावानपि येनेन्द्रो मायया पहृतो बलात्। एतस्मिन्नन्तरे क्रुद्धाः सर्वे सुरगणास्तदा रावणं विमुखीकृत्य शरवर्षैरवाकिरन्। रावणस्तु समासाद्य आदित्यांश्च वसूंस्तदा न शशाक ससङ्ग्रामे योद्धुं शत्रुभिरर्दितः। स तं दृष्ट्वा परिम्लानं प्रहारैर्जर्जरीकृतं रावणिः पितरं युद्धे दर्शनस्थो ब्रवीदिदम्। आगच्छतात गच्छामो रणकर्म निवर्तताम् जितं नो विदितं तेस्तु स्वस्थो भवगतज्वरः। अयं हि सुरसैन्यस्य त्रैलोक्यस्य च यः प्रभु स्वगृहीतो देवबलात् भग्नदर्पाः सुराः कृताः। यथेष्टं भुङ्क्ष्वलोकान् स्त्रीन् निगृह्यारातिमोजसा वृथा किं ते श्रमेणेह युद्धमद्य तु निष्फलम्। ततस्ते दैवतगणा निवृत्तारणकर्मणः तच्छ्रुत्वा रावणेर्वाक्यं शक्रहीनाः सुरागताः। अथ रणविगतः स उत्तमौजा त्रिदश रिपुः प्रथितो निशाचरेन्द्रः। स्वसुतवचनमादृतः प्रियं तत् समनुनिशम्य जगाद चैव सूनुम्। अतिबलसदृशैः पराक्रमैस्त्वं मम कुलवंशविवर्धनः प्रभो। यदयमतुल्यबलस्त्वयाद्य वै त्रिदशपतिस्त्रिदशाश्च निर्जिताः। नयरथमधिरोप्यवासवं नगरमितो भजसेनयावृतस्त्वम्। अहमपि तव पृष्ठतो द्रुतं सहसचिवैरनुयामि हृष्टवत्। अथ स बलवृतः स वाहनः स्त्रिदशपतिं परिगृह्य रावणिः। स्वभवनमधिगम्य वीर्यवान् कृतसमरान् विससर्ज राक्षसान्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 39 सर्गः। अथ 30 सर्गः। जिते महेन्द्रेति बले रावणस्य सुतेन वै प्रजापतिं पुरस्कृत्य ययुर्लङ्कां सुरास्तदा। तत्र रावणमासाद्य पुत्रभ्रातृभिरावृतम् अब्रवीत् गगने तिष्ठन् सामपूर्वं प्रजापतिः। वत्स रावण तुष्टोऽस्मि पुत्रस्य तव संयुगे अहोस्य विक्रमौदार्यं तव तुल्योऽधिकोऽपि वा। जितं हि भवता सर्वं त्रैलोक्यं स्वेन तेजसा कृता प्रतिज्ञा सफला प्रीतोऽस्मि ससुतस्य ते। अयं च पुत्रोऽतिबलस्तव रावणवीर्यवान् जगतीन्द्रजिदित्येव परिख्यातो भविष्यति। बलवान् दुर्जयश्चैव भविष्यत्येव राक्षस यं समाश्रित्य ते राजन्
स्थापितास्त्रिदशा वशे तन्मुच्यतां महाबाहो महेन्द्रः पाकशासन किं चास्य मोक्षणार्थाय प्रयच्छन्तु दिवौकसः अथा ब्रवीन्महातेजा इन्द्रजित् समितिञ्जयः अमरत्वमहं देव वृणे यद्येषमुच्यते ततो ब्रवीन्महातेजा मेघनादं प्रजापतिः नास्ति सर्वामरत्वं हि कस्यचित् प्राणिनो भुवि पक्षिणश्चतुष्पदो वा भूतानां वामौजसाम् श्रुत्वा पितामहेनोक्तमिन्द्रजित् प्रभुणाव्ययम् अथा ब्रवीत् स तत्रस्थं मेघनादो महाबलः श्रूयतां या भवेत् सिद्धिः शतक्रतु विमोक्षणे ममेष्टं नित्यशो हव्यैर्मन्त्रैः सम्पूज्य पावकम् संग्राममवतर्तुं च शत्रुनिर्जयकाङ्क्षिणः अश्वयुक्तो रथो मह्य मुपतिष्ठेत्तु विभावसोः तस्थस्यामरतास्यान्मे एष मे निश्चितो वरः तस्मिन् यद्य समाप्ते च जप्यहो मे विभावसौ युध्येयं देवसंग्रामे तदा मे स्याद्विनाशनम् सर्वो हि तपसा देव गृणोत्यमरतां पुमान् विक्रमेण मया त्वेत दमरत्वं प्रवर्तितम् एवमस्त्विति तं चाह वाक्यं देवः पितामहः मुक्तश्चेन्द्रजिताशक्रो गताश्च त्रिदिवं सुराः एतस्मिन्नन्तरे राम दीनो भ्रष्टामरद्युतिः इन्द्रश्चिन्तापरीतात्मा ध्यानतत्परतां गतः तं तु दृष्ट्वा तथा भूतं प्राह देवः पितामहः शतक्रतो किमु पुरा करोति स्म सुदुष्कृतम् अमरेन्द्रमया बुद्ध्या प्रजाः सृष्टास्तथा प्रभो एकवर्णाः समाभाषा एकरूपाश्च सर्वशः तासां नास्ति विशेषो हि दर्शने लक्षणेऽपि वा ततोऽहमेकाग्रमनास्ताः प्रजाः समचिन्तयन् सोऽहं तासां विशेषार्थं स्त्रियमेकां विनिर्ममे यत् यत् प्रजानां प्रत्यङ्गं विशिष्टं तत्तदुद्धृतम् ततो मया रूपगुणैरहल्या स्त्री विनिर्मिता हलं नामेह वैरूप्यं हल्यं तत्प्रभवं भवेत् यस्या न विद्यते हल्यं तेनाहल्येति विश्रुता अहल्येत्येव च मया तस्या नाम प्रकीर्तितम् निर्मितायां च देवेन्द्र तस्यां नार्यां सुरर्षभ भविष्यतीति कस्यैषा मम चिन्ता ततो भवतु त्वं तु शक्र तदा नारीं जानीषे मनसा प्रभो स्थानाधिकतया पत्नी ममैषेति पुरन्दर सा मया न्यासभूता तु गौतमस्य महात्मनः न्यस्ता बहूनि वर्षाणि
तेन निर्यातिता च। ततस्तस्य परिज्ञाय महास्थैर्यं महामुनेः ज्ञात्वा तपसि सिद्धिं च पत्न्यर्थं स्पर्शिता तदा। स तया सह धर्मात्मा रमते स्म महामुनिः आसन्निराशा देवास्तु गौतमे दत्तया तया। त्वं क्रुद्धस्त्विह कामात्मा गत्वा तस्याश्रमं मुनेः दृष्टवांश्च तदा तां स्त्रीं दीप्तामग्निशिखामिव। सा त्वया धर्षिता शक्र कामार्तेन समन्युना दृष्टस्त्वं स तदा तेन आश्रमे परमर्षिणा। ततः क्रुद्धेन तेनासि शप्तः परमतेजसा गतोऽसि येन देवेन्द्र दशाभागविपर्ययम्। यस्मान्मे धर्षिता पत्नी त्वया वासव निर्भयात् तस्मात् त्वं समरे शक्र शत्रुहस्तं गमिष्यसि। अयं तु भावो दुर्बुद्धे यत्स्त्वयेह प्रवर्तितः मानुषेष्वपि लोकेषु भविष्यति न संशयः। तत्रार्धं तस्य यः कर्ता त्वय्यर्धं निपतिष्यति न च ते स्थावरं स्थानं भविष्यति न संशयः। यश्च सुरेन्द्र स्यात् ध्रुवः स न भविष्यति एष शापो मया मुक्त इत्यसौ त्वां तदा ब्रवीत्। तां तु भार्यां सुनिर्भर्त्स्य सोऽब्रवीत् सुमहातपः दुर्विनीते विनिध्वंस ममाश्रम समीपतः। रूपयौवन संपन्ना यस्मात् त्वमनवस्थिता तस्माद् रूपवती लोके न त्वमेका भविष्यति। रूपं च ते प्रजाः सर्वा गमिष्यन्ति न संशयः यत्तदेकं समाश्रित्य विभ्रमोऽयमुपस्थितः। तदा प्रभृति भूयिष्ठं प्रजारूपसमन्विता सा तं प्रसादयामास महर्षि गौतमं तदा। अज्ञानाद्धर्षिता विप्र त्वद्रूपेण दिवौकसा न कामकाराद् विप्रर्षे प्रसादं कर्तुमर्हसि। अहल्यया त्वेव मुक्तः प्रत्युवाच स गौतमः उत्पत्स्यति महातेजा इक्ष्वाकूणां महारथः। रामो नाम श्रुतो लोके वनं चाप्युपयास्यति ब्राह्मणार्थे महाबाहुर्विष्णुर्मानुषविग्रहः। तं द्रक्ष्यसि तदा भद्रे ततः पूता भविष्यसि स हि पावयितुं शक्तस्त्वया यद्दुष्कृतं कृतम्। तस्यातिथ्यं च कृत्वा वै मत्समीपं गमिष्यसि वत्स्यसि त्वं मया सार्धं तदा हि वरवर्णिनि। एवमुक्त्वा तु विप्रर्षि राजगाम स्वमाश्रमं तपश्चचार सुमहत् सा पत्नी ब्रह्मवादिनः। शापोत्सर्गाद्धितस्येदं मुनेः सर्वमुपस्थितं तत्स्मरत्वं महाबाहो दुष्कृतं यत्त्वया कृतम्।
तेन त्वं ग्रहणं शत्रोर्यातो नान्येन वासव शीघ्रं वै यज यज्ञं त्वं वैष्णवं सुसमाहितः पावितस्तेन यज्ञेन यास्यसे त्रिदिवं ततः पुत्रश्च तव देवेन्द्र न विनष्टो महारणे नीतः सन्निहितश्चैव आर्यकेण महोदधौ एतच्छ्रुत्वा महेन्द्रस्तु यज्ञमिष्ट्वा च वैष्णवम् पुनस्त्रिदिवमाक्राम धन्वशासच्च देवराट् एतदिन्द्रजितो नाम बलं यत्कीर्तितं मया निर्जितस्तेन देवेन्द्र प्राणिनोऽन्ये तु किं पुनः आश्चर्यमिति रामश्च लक्ष्मणश्चाब्रवीत् तदा अगस्त्यवचनं श्रुत्वा वानरा राक्षसास्तदा विभीषणस्तु रामस्य पार्श्वस्थो वाक्यमब्रवीत् आश्चर्यं स्मारितोऽस्म्यद्य यत्तद्दृष्टं पुरातनम् अगस्त्यं त्वब्रवीद् रामः सत्यमेतच्छ्रुतं च मे एवं रामसमुद्भूतो रावणो लोककण्टकः सपुत्रो येन संग्रामे जितः शक्रः सुरेश्वरः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 30 सर्गः। अथ 31 सर्गः। ततो रामो महातेजा विस्मयात् पुनरेव हि उवाच प्रणतो वाक्य मगस्त्यमृषि सत्तमम् भगवन् राक्षसः क्रूरो यदा प्रभृति मेदिनीम् पर्यटत् किं तदा लोकाः शून्या आसन् द्विजोत्तमा। राजा वा राजमात्रो वा किं तदा नात्र कश्चन दर्शनं यत्र न प्राप्तो रावणो राक्षसेश्वरः। उताहो हतवीर्यास्ते बभूवुः पृथिवीक्षिता बहिष्कृता बरास्त्रैश्च बहवो निर्जिता नृपाः। राघवस्य वचः श्रुत्वा अगस्त्यो भगवान् ऋषिः उवाच रामं प्रहसन् पितामह इवेश्वरम्। इत्येवं बाधमानस्तु पार्थिवान् पार्थिवर्षभ चचार रावणो राम पृथिवीं पृथिवीपते। ततो माहिष्मतीं नाम पुरीं स्वर्गपुरी प्रभां सम्प्राप्तो यत्र सान्निध्यं सदासीद् वसुरेतसः। तुल्यासीन्नृपस्तस्य प्रभावाद् वसुरेतसः। अर्जुनो नाम यत्राग्निः शरकुण्डे शयः सदा। तमेव दिवसं सोऽथ हैहयाधिपतिर्बली अर्जुनो नर्मदां रन्तुं गतः स्त्रीभिः सहेश्वरः। तमेव दिवसं सोऽथ रावणस्तत्रागतः रावणो राक्षसेन्द्रस्तु तस्यामात्या न पृच्छत।
महतिः शीघ्रम् सम्यगाख्यातुमर्हथ रावणोऽहमनुप्राप्तो युद्धेप्सुर्नृपरेणः ममागमनमप्यग्रे युष्माभिः सन्निवेद्यताम् इत्येवं रावणेनोक्तास्ते मात्याः सुविपश्चितः अब्रुवन् राक्षसपति मसान्निध्यं महीपतेः श्रुत्वा विश्रवसः पुत्रः पौराणामर्जुनं गतम् अपश्रित्यागतो विन्ध्यं हिमवत्सन्निभं गिरिम् स तमभ्रमिवाविष्ट मुद्भ्रान्तमिव मेदिनीम् अपश्यद् रावणो विन्ध्य मालिखन्तमिवाम्बरम् सहस्रशिखरोपेतम् सिंहाद्युषितकन्दरम् प्रपातपतितैः शीतैः साट्टहासमिवाम्बुभिः देवदानवगन्धर्वैः साप्सरोभिः सकिन्नरैः स्वस्त्रीभिः क्रीडमानैश्च स्वर्गभूतम् महोच्छ्रयम् नदीभिः स्यन्दमानाभिः स्फटिकप्रतिमम् जलम् फणाभिश्चलजिह्वाभिरनन्तमिव विष्ठितम् उत्क्रामन्तम् दरीवन्तम् हितवत्सन्निभम् गिरिम् पश्यमानस्ततो विन्ध्यम् रावणो नर्मदाम् ययौ चलोपलजलाम् पुण्याम् पश्चिमोदधिगामिनीम् महिषैः श्रीमरैः सिंहैः शार्दूलर्क्षगजोत्तमैः उष्णाभितप्तैस्त्रिषितैः संक्षोभितजलाशयाम् चक्रवाकैः सकारण्डैः सहंसजलकुक्कुटैः सारसैश्च सदा मत्तैः कूजद्भिः सुसमावृताम् फुल्लद्रुमकृतोत्तंसाम् चक्रवाकयुगस्तनीम् विस्तीर्णपुलिनश्रोणीम् हंसावलिसुमेखलाम् पुष्परेण्वनुलिप्ताङ्गीम् जलफेनामलाम् शुकाम् जलावगाह सुस्पर्शाम् फुल्लोत्पल शुभेक्षणाम् पुष्पकादवरुह्यासु नर्मदाम् सरिताम्बराम् इष्टामिव वराम् नारी मवगाह्य दशाननः स तस्याः पुलिने रम्ये नानामुनिनिषेविते उपोपविष्टः सचिवैः सार्धम् राक्षसपुङ्गवः प्रख्याय नर्मदाम् शोध गङ्गेयमिति रावणः नर्मदा दर्शने हर्ष माप्तवान् सदशाननः उवाच सचिवांस्तत्र सलीलम् शुकसारणौ एष रश्मिसहस्रेण जगत्कृत्वेव काञ्चनम् तीक्ष्णतापकरः सूर्यो नभसो मध्यमा स्थितः मामासेनम् विदित्वैव चन्द्रायति दिवाकरः नर्मदा जलशीतश्च सुगन्धिः श्रमनाशनः मद्भयादनिलो ह्येष वात्यसौ सुसमाहितः इयं वापि सरिच्छ्रेष्ठा नर्मदा नर्मवर्धिनी न क्रमेण विहङ्गोर्मिः सभयेवाङ्गना स्थिता तद्भवन्तः क्षताः शस्त्रैर्
नृपैरिन्द्रसमैर्युधि चन्दनस्य रसेनेव रुधिरेण समुक्षिताः ते यूयमवगाहध्वम् नर्मदां शर्मदां शुभाम् सार्वभौममुखामत्ता गंगामिव महागजाः अस्यां स्नात्वा महानद्यां पाप्मनो विप्रमोक्ष्यथ अहमप्यद्य पुलिने शरदिन्दुसमप्रभे पुष्पोपहारं शनकैः करिष्यामि कपर्दिनः रावणेनैव मुक्तास्तु प्रहस्तशुकसारणाः समहोदरधूम्राक्षा नर्मदां विजगाहिरे राक्षसेन्द्रगजैस्तैस्तु क्षोभिता नर्मदा नदी ततस्ते राक्षसाः स्नात्वा नर्मदायां महाबलाः उत्तीर्य पुण्यान्याजर्हुर्बल्यर्थं रावणस्य तु नर्मदापुलिने हृद्ये शुभ्राभ्रसदृशप्रभे राक्षसैस्तु मुहूर्तेन कृतः पुष्पमयो गिरिः पुष्पेषूपहृतेष्वेवं रावणो राक्षसेश्वरः अवतीर्णो नदीं स्नातुं गंगामिव महागजः तत्र स्नात्वा च विधिवज्जप्त्वा जप्यमनुत्तमम् नर्मदा सलिलात् तस्मादुत्ततारस रावणः ततः क्लिन्नाम्बरं त्यक्त्वा शुक्लवस्त्रसमावृतः रावणं प्राञ्जलिं यान्त मन्वयुः सर्वराक्षसाः तद्गतिवशमापन्ना मूर्तिमन्त इवाचलाः यत्र यत्र च याति स्म रावणो राक्षसेश्वरः जाम्बूनदमयं लिङ्गं तत्र तत्र स्मनीयते बालुकावेदि मध्ये तु तल्लिङ्गं स्थाप्य रावणः अर्चयामास गन्धैश्च पुष्पैश्चामृतगन्धिभिः ततः सतामार्तिहरं परम्बरं वरप्रदं चन्द्रमयूखभूषणम् समर्चयित्वा स निशाचरो जगौ प्रसार्य हस्तान् प्रणनर्त चाग्रतः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये उत्तरकाण्डे 31 सर्ग